समीरणं महाबलं समर्च्य पुण्यकर्मणा गिरीन्द्रकाननेञ्जन तमाञ्जनेयमीश्वरं धराधरेन्द्रसन्निभं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं विलोक्य भास्करं मुदाति पाटलं सकौतुकं फलं हृदैव भावयन् गृहीतुमिच्छया तदा समुज्जगामयो महाजवेन तं शिशुं सदा भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं चतुर्मुखादिदेववृन्दवर्धितात्मवैभवं निजेन बालचेष्टितेन मातृसौख्यवर्धनं तपस्वी बृन्ददत्तशापविस्मृतात्मवैभवं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं विशुद्धवस्त्रधारिणं सितोपवीतभूषणं विशालवक्षसं विभुं विनीतभावसंयुतं जितेन्द्रियं च वर्णिनं सुवर्णकान्तिविग्रहं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं सरोजबन्धुशिष्यभावमेत्य साधुशिक्षित श्रुतिस्मृतीतिहासमुख्य सर्वशास्त्रपण्डितं किरीटकुण्डलादिदिव्यरत्नभूषणाञ्चितं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं वामतङ्गशैलसानुवासिनं विलासिनं दिनेशसूनुशोकनाशकारिणं तपोधनं सुरेशपुत्रदर्पशैलवज्रमाश्रितप्रियं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं इष्टदैव रामपाददर्शनाप्तकौतुकं कपीशराघवेश सख्यकारिणं कलानिधिं सुरेन्द्रसूनुनाशकारि रामबाणसाक्षिणं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं देहराजकन्यकादिदृक्षया वनान्तरे परिव्रजन्तमादरेण वानरैः समन्वितं स्वयं प्रभासमर्चितं स्वकीयतापवारकं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं जटायुसोदरार्तिहारि रामनामबोधकं समुद्रतीरमागतं च सुप्रसन्नसुन्दरं वयोतिवृद्धजाम्बवत् प्रशंसितात्मवैभवं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं महेन्द्रपर्वताग्रशोभिपादपङ्कजं प्रभुं जपन्तमादरेण राम राघवेति सुस्वरं प्लवन्तमम्बरेऽपि धीरमण्डदेशसन्निभं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं जलेशपर्वतेश भक्तिपूर्वपूजितातिथिं विरुद्धदक्षकन्यकाविशालवक्त्रगामिनं सुदुष्टचित्तसिंहिका सुहारिणं विहारिणं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं सुवेलशैलमूर्धनि प्रकाशरूपमास्थितं प्रदोषकालपूर्णचन्द्रदर्शनप्रतोषितं पुरीप्रवेशकाललब्धलङ्किणी भयङ्करं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं गृहे गृहे विदेहकन्यकां निशान्तरे सतीं विजित्य दुःखितं भृशं विविक्तदेशमागतं प्रसीद राम राघवेति कीर्तयन्
वायुनन्दनम् अशोककाननस्थितां विलोक्य जानकीं मुदा समस्थितं च शिंशुपातरौ निशान्तरे कपिं स्मरन्तमादरेण राममार्तबन्धुमव्ययं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् कराङ्गुलीयकं प्रभोः प्रदाय रामवैभवं निगद्य सान्त्वयन्तमातुराञ्च रामवल्लभां प्रगृह्य तच्छिरोमणिं प्रहृष्टमञ्जनासुतं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् अशोककाननं तथा विनाशयन्तमागतं रणेऽपि जम्बुमालिनं च मूपतींश्च पञ्चतां निहत्य चाक्षमिन्द्रजिन् महास्त्रताडितं प्रभुं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् निशाचरेन्द्रसन्निधौ निगद्य रामवैभवं ददाह तत्पुरीं च यस्ववालवन्निनापितं महापराक्रमं महामतिं महाबलं हरिं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् विलङ्घ्य सागरं पुनः समागतं समर्चितं बलिमुखैर्महाबलैः प्रयान्तमादरात् पुरीं मधुन्मदांश्च तान्पति प्रहर्षयन्तमद्भुतं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् प्रदाय जानकी शिरोमणिं रघुत्तमायतं सुसान्त्वयन्तमातुरं निजप्रभुं रघुत्तमं प्रसन्नराघवेण सम्प्रपूजितं प्रभोः प्रियं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् प्रभुत्तमस्य वाहकत्वमागतं स्वयं मुदा विभीषणं च राघवेण योजयन्तमादरात् महाचलैर्विधाय सेतुमर्चितं नलेन तं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् महीरुहैर्महीधरैर्निहत्य तान् निशाचरान् निजांशपीठसुस्थितं रघुत्तमं विधाय च इतस्ततो रणाङ्गणे नटन्तमादरेण तं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् रणाङ्गणे निपातितौ रघुत्तमौ विलोक्यतौ महौषधाचलं मुदा निनाययो महाबल समुत्थितौ च राघवौ विलोक्य यस्तुतोषतं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् निहत्य रावणं प्रभुः प्रियामवाप्यतां पुनः पुरीमुपागतो हि मा विषीद रामसोदर इति प्रसान्त्वयन्तमादरेण भक्तपुङ्गवं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् वरासनस्थितं प्रभुं विधाय राममादरात् किरीटशोभितं मुदा विलोकयन्तमक्षयं पदाम्बुजं करेण तस्य लालयन्तमच्युतं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् विदेहजाकराम्बुजेन दत्तरत्नमालिकां करे निधाय तारकं मनुञ्जपन्तमादरात् सदा पठन्तमद्भुतं चरित्रमीश्वरस्य तं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनम् उपेत्य तत्परं पदं मुनीन्द्रवृन्दकाङ्क्षितं सदैव गन्धमादने वसन्तमादरेण तं
फाल्गुनध्वजेव साम्यहं युधीति च वरं प्रदाय तोषयन्तमर्तिकल्पकाधिकं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनं नृसिंहपादपङ्कजं विलोकयन्तमादरात् कृताञ्जलिं च नाम शैलमूलदेशवासिनं रमाकृपाकटाक्षशीतबाष्पवारिपूरितं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् भजामि वायुनन्दनं मुखानि पञ्चदर्शयन् शिवांशमात्मनः परं प्रकाशयत्यलं हि यस्तमेव रामकिङ्करं समस्तमन्त्ररूपिणं समस्तयन्त्रवेदिनं भजामि वायुनन्दनं भजज्जनार्तिहारिणं भजामि वायुनन्दनं भजज्जनार्तिहारिणम् यः पठेद् हनुमत्स्तोत्रं प्रेमिकेन्द्रप्रकीर्तितम् स प्राप्नोति परां भक्तिं सीतापतिपदाम्बुजे